उदुत्यमिति सूक्तस्य। प्रस्कण्वः काण्वर्षिः। सूर्यो देवता। गायत्री छन्दः। अन्ते चतुर्णाम् अनुष्टुप् छन्दः। जपे विनियोगः। ॐ उदुत्यञ्जातवेदसं देवं वाहन्ति केतवाः। दृशे विश्वाय सूर्यम्। अपत्येतायवो यथा नक्षत्रायन्त्यक्तुभिः। सूराय विश्वचक्षसे। अदृश्रमस्य केतवो विरश्मयो जनान् भ्राजन्तो अग्नयो यथा। तरणिर्विश्वदर्शतो ज्योतिष्कृदासि सूर्या। विश्वमाभासि रोचनम्। प्रत्यङ् देवानां विशः प्रत्यङ्मुदेशि मानुषान्। प्रत्यङ् विश्वं स्वर्दृशे। येनापावकचक्षासा भुरण्यन्तम् जनान् त्वं वारुण पश्यासि। विद्यामेषि रजस्प्रत्वहामिमानो अक्तुभिः। पश्यन् जन्मानि सूर्य। सप्तत्वा हरितो रथे वहन्ति देव सूर्य। शोचिष्केशं विचक्षण। अयुक्त सप्तशुन्धुवः सूरो रथस्य नप्त्याः। ताभिर्याति स्वयुक्तिभिः। उद्वयं तमासस्परिज्योतिष्पश्यन्त उत्तारम्। देवं देवत्रा सूर्यमगन् मज्ज्योतिरुत्तमम्। उद्यन्नद्यमित्रमः आरोहन्नुत्तारान् दिवम्। हृद्रोगम् ममासूर्यहरिमाणम् च नाशया। शुकेषु मे हरिमाणम् रोपणाकासु दध्मसि। अथो हारिद्रवेषु मे हरिमाणम् निदध्मसि। उदागादयमादित्यो विश्वेन सहसा सह। द्विषन्तम् मह्यम् रन्धयन्मो अहम् द्वेषते राधम्। चित्रम् देवानामित्यस्य सूक्तस्य। कुत्स आङ्गीरसर्षिः। सूर्यो देवता। त्रिष्टुप् छन्दः। जपे विनियोगः। ॐ चित्रम् देवानामुदागादनेकम् चक्षुर्मित्रस्य वरुणस्याग्नेः। आप्राद्या वा पृथिवी अन्तरिक्षम् सूर्या आत्मा जगातस्तस्थुषश्च। सूर्यो देवीमुषसं रोचामानां मर्यो न योषामभ्येति पश्चात्। यत्रा नरो देवयन्तो युगानि वितन्वते प्रति भद्राया भद्रम्। भद्रा अश्वा हरितः सूर्यस्य चित्रायेतग्वा अनुमाद्यासः। नमस्यन्तो दिव आपृष्ठमस्तुः परिद्या वा पृथिवीयन्ति सद्यः। तत्सूर्यस्य देवत्वं तन्माहित्वं मध्याकर्तोर्वितातं सञ्जाभारा। यदेदयुक्तहरितः सधस्तादाद्रात्रे वासस्तनुते सिमस्मै। तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्योरुपस्थे। अनन्तमन्यद्रुषादस्य पाजः कृष्णमन्यद्धरितः सम्भारन्ते। अद्यादे एवावुदिता सूर्यस्य निरंहासः पिप्रता निरावद्यात्। तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यौ।